Jai Shri Krishna. On the occasion of Sri Rama Bhakta Hanuman Jayanti, Shlokas recitation. Dhyana Shlokas. शुक्लां भरदनं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीशाध्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यासुः तन्नमामि गजाननं दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयीम् अक्षमालां ददाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिं यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतभाराशीं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धो सलिलं सलीलं यशोकवहनिं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगिता अजाड्यं वाक्पटुत्वं च हनूमत्स्मरणात् भवेत् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि। यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबध्यातरात् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणैः अत्यन्तसोपद्रवं संसारं सविहाय गच्छति पुमान् विष्णोः पदं शाश्वतं तदुभगदसंहाससन्धियोगं सममधुरोपणथार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वधं निशामयध्वम् वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनं पुण्या रामायणमहानदी श्लोकसारजलाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम् वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसाधासीत् साक्षात् रामायणात्मना। वैदेहि सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते
तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् वामी भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वाय्वादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम् नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। శ్రీ ఆదిత్య హృదయ స్తోత్రం. తతో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం చాగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం దైవతైష సమాగమ్య ద్రష్టుమభ్యాగతోరణం ఉపాగమ్యాబ్రవీత్ రామం అగస్త్యో భగవాన్ ఋషిః రామ రామ మహాబాహో శృణు గుహ్యం సనాతనం येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्. सर्वदेवात्मको हेशः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिकवस्तिभिः एष ब्रह्माश्च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो तनदकालः यमः सोमो यमाम्पतिः विदरो वसवः साध्यः यस्मिनौ मरुदो मनुः वायुर्वर्णि प्रजाप्राणः ऋदुगर्धा प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदस्व सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मदनशम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भस्त्रिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनासनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रः विन्ध्यवीतिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पदये दीनाधिपदये नमः जयाय जयभद्राय हरिशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सागराय नमो नमः
नाम पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेच्छानाच्युदेशाय सूर्यादित्यवर्चसे वासुदे सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मनि कृतनग्नाय देवाय ज्योतिषाम्पतये नमः। सप्तचामीकरापाय ब्रह्मणे विश्वकर्मणे नमः समोदीनिघ्नाय रवये लोकसाक्षिणे। नासक्येषैव भूतं तथैव सृजति प्रभुः पायत्येष तपत्येषः वर्षत्येष कपस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रंश फलं शैवग्निहोत्रिणां वेधा च क्रतवच्चैव क्रतूणां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः एनमावत्सु पृच्छ्वेषु कान्दारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसत्सीदति राघव पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथा कथम् एतत् श्रुत्वा मकातेजाः नष्टसोऽभवत् तारयामास सुप्रीतः राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिरासम्य शुचिर्भूत्वा धनुराताय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन मगधा वधेदस्य त्रुधोऽभवत् अदरविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रदृश्यमाणः निशिचरपति संशयं विदित्वा सुरगणमत्यगतो वसस्परेति। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे आदित्यहृदयं नाम सप्ताधिकशततमः सर्गः। श्रीरामादीनाम् अवतारः। निर्वृत्ते तु कृतौ स्वस्मिन् हयमेधे महात्मनः प्रतिगृह्य सुराभागान् प्रतिजग्मुर्यथागतम् समाप्तदीक्षानियमः पत्नीगणसमन्वितः प्रविवेश पुरीं राजा सभृत्य बलवाहनः यथार्हं पूजितास्तेन राज्ञा वै पृथिवीश्वराः मुदिता प्रययोर्देशान् प्रणम्य मुनिपुङ्गवम्। श्रीमदां गच्छदां तेषां स्वपुराणि पुरा ततः बलानि राज्ञां शुभ्राणि प्रहृष्टानि च काशिरे गदेषु पृथ्वीशेषु राजा दशरथः पुनः प्रविवेश पुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमं शान्तया प्रययौ सार्धं ऋष्यशृङ्गसुपूजितः अन्वीयमानो राज्ञाथ सानुयात्रेण धीमता। एवं विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवास सुहृदस्तत्र पुत्रोत्पत्तिं विचिन्तयन् ततो यज्ञे समाप्तेदु ऋतूनां षट् समत्युः ततस्तद्वादशे मासे चैत्रे नावमिगे दिदौ नक्षत्रे दिदैवैत्ये स्वोच्चः संस्थेषु पञ्चसु।
ग्रहेषु कर्कडे लग्ने वाक्पदा बिन्दुना सह प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयत् रामं दिव्यलक्षणसंयुतं विष्णोरर्थं महाभागं पुत्रमैक्ष्वाकुनन्दनम् कौसल्या सुषुभेतेन पुत्रेणामिद तेजसा यदा वरेण देवानाम् अदितिर्वज्रपाणिना भरतो नाम कैकेय्यां जङ्गे सत्यपराक्रमः साक्षात् विष्णोश्चतुर्भागः सर्वैः समुदितो गुणैः अथ लक्ष्मणशत्रुघ्नौ सुमित्रा जनयत् सुतौ वीरौ सर्वास्त्रकुशलौ विष्णोरर्धसमन्वितौ पुष्ये जातस्तु भरतः मीनलग्ने प्रसन्नदीः सार्पे जातौ तु सौमित्री कुलीरेऽभ्युदिते रवौ राज्ञः पुत्रा महात्मानः चत्वारो जघ्निरे पृथक् गुणवन्तोऽनुरूपाश्च रुच्या प्रोष्ठपदोपमाः जहुः कलञ्च गन्धर्वाः नृतश्चाप्सरो गणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च काच्युता उत्सवश्च महानासीत् अयोध्यायां जनाकुलः रत्याश्च जनसम्भादाः नटनर्तकसङ्कुलाः गायकैश्च वीराविण्यः वादकैश्च तथा परैः प्रदेह्यांश ददौ राजा सूतमागधवन्दिनां ब्राह्मणेभ्यो ददौ वित्तं गोधनानि सहस्रशः सौमित्रं लक्ष्मणविति शत्रुघ्नमपरं तथा वसिष्ठपरमप्रीतः नामानि कृतवान् तथा ब्राह्मणान् बोधयामास भौरजानपदानपि अदधात् ब्राह्मणानां च रत्नौकममितं बहु तेषां जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषां केतुरिव ज्येष्ठः रामो रतिकरपितुः बभूव भूयो भूतानां स्वयं भूरिव सम्मतः सर्वे वेदविदशूराः सर्वे लोकहिते रताः सर्वे ज्ञानोपपन्नाश्च सर्वे समुदिता गुणैः तेषामभिमगादेजाः रामः सत्यपराक्रमः इष्टसर्वस्य लोकस्य शशाङ्कः इव निर्मलः गजस्कन्धे स्वभृष्टे च रथसर्यासु सम्मतः धनुर्वेदे च निरतः पितृशुश्रूषणे रतः बाल्यात् प्रवृत्ति सुग्निक्तः लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नः बहिः प्राण इवापरः न च तेन विना निद्रां लभते पुरुषोत्तमः पृष्ठमन्नमुपानीतम् अश्नाति न हितं विना परदस्यापि शत्रुघ्नः लक्ष्मणं वरजोहित प्राणे प्रियतरो नित्यं तस्य सासित्तदा प्रिया चचदुर्भिर्महाबाहि
पुत्रै दशरथप्रियै बभूव परमप्रीतः देवैरिव पितामह ते यदा ज्ञानसम्पन्ना सर्वे समुदिता गुणै ह्रीमन्दकीर्तिमन्दश्च सर्वज्ञदीर्घदर्शिनः तेषां हेवं प्रभावानां सर्वेषां दीप्ततेजसां पिता दशरथो हृष्टः ब्रह्मा लोकाधिपो यथा ते चापि मनुजव्याघ्राः वैदिकाध्ययने रताः गुरुशुश्रूषणपराः धनुर्वेदे च निष्ठिताः अथ राजा दशरथः तेषां धारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्यायः स बान्धवः। दस्य चिन्तयामानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन् महातेजाः विश्वामित्रो महामुनिः स राज्ञो दर्शनाकाङ्क्षीत् द्वारयात्यक्षनुवाचः शीघ्रमायात मां प्राप्तं कौशिकं कादिनन्दनं दर्शयित्वा वचनं दस्य राज्ञो वेश्म प्रदुद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः देहत्वा राजभवनो विश्वामित्रवेदयामासु समाहितः प्रत्युज्जगामा संहृष्टो ब्रह्माणमिव वासमय सदृष्ट्वा ज्वलितं दित्या तापसं संसिदं हृदौ प्रगृष्टवदनो राजा तदोग्यं समुपाहरणे साराङ्ग्या प्रतिकृकार्क्यं शास्त्रादृष्टेन कर्मणा कुशलं साव्ययं सैव पर्यपृच्छन्नराधिपं पुरे कोशे जपणपते पाण्डवेषु सुहृत्सु स कुशलं कौशिको राञ्चः पर्यपृच्छत्सु धार्मिकः अपि ते सन्नदा सर्वे सामन्दारिभवोजिताः दैवं शमानुषं सैव कर्मदेशात्वनुष्ठितम् वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषीं चान्द्यान् यथा न्यायं महाभागानुवाचः ते सर्वे हृष्टमनसः ततो राज्ञो निवेशनं विविशुः पूजितास्तत्र निषेधुच्च यथार्हतः अधहृष्टमना राजा विश्वामित्रं महामुनिम् उवाच परमोदारः हृष्टः समभिपूजयन् यदा मृदस्य सम्प्राप्तिर्यदा वर्षमनोदके यदा सदृशदाद्रेषु पुत्रजन्म प्रशस्यते प्रणष्टस्य यदा लाभः यदा हर्षो महोदये तदैवागमनं मन्ये स्वागतं ते महामुने कं च ते परमं कामं करोमि किमु हर्षितः पात्रपूतोऽसि विप्रदिष्ट्या प्राप्तोऽसि धार्मिकः अद्य मे सफलं जन्म जीवितं च सुजीवितं पूर्वं राजर्षिशब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वमनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भुतमिदं विप्र पवित्रं परमं मम शुभक्षेत्रगतश्चाहं तव सन्दर्शनात् प्रभो।
ब्रूहि यत्प्रार्थितं तुभ्यं कार्यमागमनं प्रति चाम्यनुगृहीतोऽहं त्वदर्थं परिवृत्तये कार्यस्य न विमर्शं च गन्तुमर्हसि कौशिक कर्ता साकम् अशेषेण दैवतं हि भवान् मम मच्चायमनुप्राप्तः महानभ्युदयो द्विज तवागमनजः कृत्स्नः धर्मश्चानुत्तमो मम इति हृदयसुखन्निशम्य वाक्यम् श्रुतिसुखमात्मवता विनीतमुक्तम् प्रथितगुणयशा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 18 सर्गः। श्रीरामसीताविवाहः। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम् तस्मिंस्तु दिवसे धीरक युधाजित् समुपेयिवान् पुत्रके गयराजस्य साक्षात् भरतमातुलः पृष्ट्वा च कुशलं राजानमित्रमब्रवीत् केकयाधिपति राजा स्नेहात् कुशलमब्रवीत् येषां कुशलकामोऽसि तेषां सप्रत्यनामयम्। स्वश्रियं मम राजेन्द्र द्रष्टुकामो महापतिः तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मतिलाम् उपयातांस्तु त्वया सह महीपते त्वरयाभ्युपयातोऽहं द्रष्टुकाम स्वसुतम् अथ राजा दशरथः प्रियातिथिमुपस्थितम् दृष्ट्वा परमसत्कारे पूजार्नार्हम् अपूजयत् तदस्तमूषितो रात्रिं सह पुत्रैर्महाद्भिः प्रभाते पुनरुत्थाय कृत्वा कर्माणि तत्त्ववेत् ऋषींस्तथा पुनरुत्थाय यज्ञावाडमुपागमत् युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः प्रातृभिः सहितो राम कृतकौतुक मङ्गलः। वसिष्ठं पुरतः कृत्वा महर्षीन् अपरानपि वसिष्ठो भगवानेत्य वैदेहीमिदमब्रवीत् राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठः दातारमभिकाङ्क्षते दातृप्रतिगृहीतृभ्यां सर्वार्था सम्भवन्ति स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम्। इत्युक्तः परमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यं परमधर्मवित् कस्थितः प्रतिहारो मे कस्याज्ञां सम्प्रतीक्षते स्वगृहे को विचारोऽस्ति यथा राज्यमितं तव कृतकौतुक सर्वस्वाहा वेदिमूलमुपागताः मम कन्या मुनिश्रेष्ठ दीप्तावन्वह्नेर्रिवाचिषः सद्योऽहं त्वत्प्रतीक्षोऽस्मि वेद्यामस्यां प्रतिष्ठितः अविघ्नं क्रियतां सर्वं किमर्थं हि विलम्ब्यते तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि ततो राजा विदेहानां वसिष्ठमिदमब्रवीत् कारयस्व ऋषे सर्वान् ऋषिभिः सह धार्मिक।
रामस्य लोकरामस्य प्रियां वैवाहिकीं प्रभो तदेत्युक्त्वा दुर्जनगं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य सदानन्दं सदानन्दं च धार्मिकं प्रभामध्ये विधिवत् वेदीं कृत्वा महादभाः अलञ्चकारतां वेदीं कन्दपुष्पैः समन्दतः सुवर्णपालिकाभिश्च चित्रकुम्भैश्च साङ्गुरैः अङ्गुराढ्यैः सरावैश्च दूबपाद्रैः सदूबहैः सङ्गपात्रैः श्रुवैस्तद्भिः पात्रैत्यादिभूजितैः राजपूर्णैश्च पात्रीभिः अक्षदैरभि संस्कृतैः दर्भैः समैः समार्दीर्य विधिवन्मन्त्रपूर्वकम् अग्निमाधाय दं वेद्यां विधिमन्त्रपुरस्कृतं जुहवाक्नौ महातेजाः वसिष्ठो गवः ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्ने संस्थाप्य राघवाभिमुखे तदा अब्रवीत् जनको राजा कौसल्या आनन्दवर्धनम् इयं सीता मम सुता सह धर्मचरी तव प्रतीच्छैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपत् राजा मन्त्रभूतं जलं तथा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभिर्घोषः पुष्पवर्षो महानभूत् एवं तत्त्वा सुतां सीतां मन्त्रोदगपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुत लक्ष्मणा गच्छ पत्रं ते ऊर्मिलामुद्यतां मया प्रतीच्य पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्त्वा जनकः भरतं साप्यपाशत गृहाणपाणिं माण्डव्याः पाणिना रघुनन्दन शत्रुघ्न चाभिधर्मात्मा अब्रवीन्मिथिलेश्वरः श्रुतकीर्त्योर्महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः ईदृशे वर्तमाने तु तूर्योद्घुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्यामहौजसः अथोपकार्यं जग्मुस्ते स भार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सऋषिः सङ्घः स बान्धवः पुष्पवृष्टिर्महत्यासि अन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिर्घोषैः गीतवादित्रनिस्वनैः ननृतुश्चाप्सरः सङ्गाः गन्धवार्षजगोत्कलं विवाहे रघुमुख्यानां तदद्भुतमदृश्यत ईदृशे वर्तमाने तु तूर्योद्घुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्यामहौजसः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे
त्रिसप्ततितमः सर्गः। रामसीताविवाहः सम्पूर्णः। स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः। अदनाः सदनाः सन्तु जीवन्तु शरदां शतं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम्। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलम्। यन्मङ्गलं सुवर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। अमृतोत्पादने दैत्यान् ज्ञतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतः विष्णोरमिततेजसः यदासीन्मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋतवः सागराद्वीपा वेदालोकादिशश्च ये मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.